ओम नमः सर्वपितार्थाय गणाधारे साक्षायोऽयं प्रणमस्तु प्रयत्नेनमयाकृता यतक्षरपदभ्रष्टं मात्राहीनं तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते पापोऽहं पापकर्मः पापात्मा पापसम्भवः त्राहिणं पुण्डरीकाक्षर सर्वपापहरः काले वर्षितो पृथ्वी शक्तिशाली देशो यक्षो वरेको ब्राह्मणा सन्तु निर्भया स्वस्तिक्रियाभ्या परिपालयन्त्यां न्यायेन मार्गेण महीमहीसा वो ब्राह्मणेभ्यो सुखमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् श्री बालकृष्ण की